रामनमस्कारस्तोत्रम्। ॐ श्री हनुमान उवाच तिरश्चामपि राजेति समवायं समीयुषां यथा सुग्रीवमुख्यानां यस्तमुग्रं नमाम्यहम्। सकृदेव प्रपन्नाय विशिष्टायैव यत्प्रियं विभीषणायादिष्टतटे यस्तं वीरं नमाम्यहं। यो महान् पूजितो व्यापी महाब्दे करुणामृतं स्तुतं जटायुना येन महाविष्णुं नमाम्यहं। तेजसाप्यायिता यस्य ज्वलन्ति ज्वलनादयः प्रकाशते स्वतन्त्रो यस्तं ज्वलन्तं नमाम्यहं। सर्वतोमुखता येन लीलया दर्शितारणे राक्षसेश्वरयोधानां तं वन्दे सर्वतोमुखं। नुभावं तु प्रपन्नानां हीनस्ति च तत् यथा नृषु सिंहः सत्त्वेष्विक्रोत्कृष्टस्तं नृसिंहं नमाम्यहं। यस्माद्गृह्यति वातार्कज्वलेन्द्राः समुद्यवः भियं दिनोति पापानां भीषणं तं नमाम्यहं। परस्य योग्यतापेक्षारहितो नित्यमङ्गलं ददात्येव निजौदार्यादस्थं भद्रं नमाम्यहं। यो मृत्युं निजदासानां मारयत्यखिलेष्टदः तत्रोदाह्यतयो ब्रह्म्यो मृत्युमृत्यं नमाम्यहं। यत्पादपद्मप्रणतो भवेत्तमपुरुषः तमीशं सर्वदेवानां नमनीयं नमाम्यहम्। आत्मभावं समुक्षिप्य दास्येनैव रघुत्तमं भजेऽहं प्रत्यहं रामं ससीतं सह लक्षणं। नित्यं श्रीरामभक्तस्य किङ्करा यमकिङ्कराः शिवमत्यो दिशस्तस्य सिद्ध्यस्तस्य दासिकाः। इदं हनुमता प्रोक्तं मन्त्रराजात्मकं स्तवं पठेदनुदिनं यस्तु स रामे भक्तिमान् भवेत्।